श्रीगणेशाय नमः। आचम्य प्राणायामं सङ्कल्पं च कृत्वा दक्षिणहस्ते वक्रतुण्डाय नमः, वामहस्ते शूर्पकर्णाय नमः, ओष्ठे विघ्नेशाय नमः, अधरोष्ठे चिन्तामणये नमः, सम्पुटे गजाननाय नमः, दक्षिणपादे लम्बोदराय नमः, वामपादे एकदन्ताय नमः, शिरसि एकदन्ताय नमः, चिबुके ब्रह्मणस्पतये नमः, दक्षिणनासिकायां विनायकाय नमः, वामनासिकायां ज्येष्ठराजाय नमः, दक्षिणनेत्रे विकटाय नमः, वामनेत्रे कपिलाय नमः, दक्षिणकर्णे धरणीधराय नमः, वामकर्णे आशापुरकाय नमः, नाभौ महोदराय नमः, हृदये धूम्रकेतवे नमः, ललाटे मयूरेशाय नमः, दक्षिणबाहो स्वानन्दवासकारकाय नमः, वामबाहो सच्चित्सुखधाम्ने नमः। इति मुद्गलपुराणोक्तो गणेशन्यास समाप्त। श्रीगणेशाय नमः। आचम्य प्राणायामं सङ्कल्पं च कृत्वा दक्षिणहस्ते वक्रतुण्डाय नमः, वामहस्ते शूर्पकर्णाय नमः, ओष्ठे विघ्नेशाय नमः, अधरोष्ठे चिन्तामणये नमः, सम्पुटे गजाननाय नमः, दक्षिणपादे लम्बोदराय नमः, वामपादे एकदन्ताय नमः, शिरसि एकदन्ताय नमः, चिबुके ब्रह्मणस्पतये नमः, दक्षिणनासिकायां विनायकाय नमः, वामनासिकायां ज्येष्ठराजाय नमः, दक्षिणनेत्रे विकटाय नमः, वामनेत्रे कपिलाय नमः, दक्षिणकर्णे धरणीधराय नमः, वामकर्णे आशापुरकाय नमः, नाभौ महोदराय नमः, हृदये धूम्रकेतवे नमः, ललाटे मयूरेशाय। सुरेशाय नमः। दक्षिणबाहो स्वानन्दवासकारकाय नमः। वामबाहो सच्चित्सुखधाम्ने नमः। इति मुद्गलपुराणोक्तो गणेशन्यास समाप्त। श्रीगणेशाय नमः। आचम्य प्राणायामं सङ्कल्पं च कृत्वा दक्षिणहस्ते वक्रतुण्डाय नमः। वामहस्ते शूर्पकर्णाय नमः। ओष्ठे विघ्नेशाय नमः। अधरोष्ठे चिन्तामणये नमः। सम्पुटे गजाननाय नमः। दक्षिणपादे लम्बोदराय नमः। वामपादे एकदन्ताय नमः। शिरसि एकदन्ताय नमः। चिबुके ब्रह्मणस्पतये नमः। दक्षिणनासिकायां विनायकाय नमः। वामनासिकायां ज्येष्ठराजाय नमः। दक्षिणनेत्रे विकटाय नमः। वामनेत्रे कपिलाय नमः। दक्षिणकर्णे धरणीधराय नमः। वामकर्णे आशापुरकाय नमः। नाभौ महोदराय नमः। हृदये धूम्रकेतवे नमः। ललाटे मयूरेशाय नमः। दक्षिणबाहो स्वानन्दवासकारकाय नमः। वामबाहो सच्चित्सुखधाम्ने नमः। इति मुद्गलपुराणोक्तो गणेशन्यास समाप्त। श्रीगणेशाय नमः। आचम्य प्राणायामं सङ्कल्पं च कृत्वा दक्षिणहस्ते वक्रतुण्डाय नमः। वामहस्ते शूर्पकर्णाय नमः। ओष्ठे विघ्नेशाय नमः। अधरोष्ठे चिन्तामणये नमः। सम्पुटे गजाननाय नमः। दक्षिणपादे लम्बोदराय नमः। वामपादे एकदन्ताय नमः। शिरसि एकदन्ताय नमः। चिबुके ब्रह्मणस्पतये नमः। दक्षिणनासिकायां विनायकाय नमः। वामनासिकायां ज्येष्ठराजाय नमः। दक्षिणनेत्रे विकटाय नमः। वामनेत्रे कपिलाय नमः। दक्षिणकर्णे धरणीधराय नमः। वामकर्णे आशापुरकाय नमः। नाभौ महोदराय नमः। हृदये धूम्रकेतवे नमः। ललाटे मयूरेशाय नमः। दक्षिणबाहो स्वानन्दवासकारकाय नमः। वामबाहो सच्चित्सुखधाम्ने नमः। इति मुद्गलपुराणोक्तो गणेशन्यास समाप्त। श्रीगणेशाय नमः। आचम्य प्राणायामं संकल्पं च कृत्वा दक्षिणहस्ते वक्रतुण्डाय नमः। वामहस्ते शूर्पकर्णाय नमः। ओष्ठे विघ्नेशाय नमः। अधरोष्ठे चिन्तामणये नमः। सम्पुटे गजाननाय नमः। दक्षिणपादे लम्बोदराय नमः। वामपादे एकदन्ताय नमः। शिरसि एकदन्ताय नमः। चिबुके ब्रह्मणस्पतये नमः। दक्षिणनासिकायां विनायकाय नमः। वामनासिकायां ज्येष्ठराजाय नमः। दक्षिणनेत्रे विकटाय नमः। वामनेत्रे कपिलाय नमः। दक्षिणकर्णे धरणीधराय नमः। वामकर्णे आशापुरकाय नमः। नाभौ महोदराय नमः। हृदये धूम्रकेतवे नमः। ललाटे मयूरेशाय नमः। दक्षिणबाहो स्वानन्दवासकारकाय नमः। वामबाहो सच्चित्सुखधाम्ने नमः। इति मुद्गलपुराणोक्तो गणेशन्यास समाप्त।